हिरण्याक्षे पौत्रिप्रवरवपुषा देवभवता हतेशोगक्रोध ग्लपितधृतिरेतस्य सहजः हिरण्यप्रारम्भः कशिपुरमरारादिसदसि प्रतिज्ञामातेने तव किल वधातं मधुरिपो विधातारं घोरं सकलु तपसि त्वा न चिरतः पुरः साक्षात् कुर्वन् सुरनरमृगाद्यैरनिधनं वरं लब्ध्वा दृप्तो जगदिह भवन्नायकमिदं परिक्षुन्दन्निन्द्राद् अहरत दिवं त्वामगणयन् निहन्तुं त्वां भूयः तव पदमवाप्तस्य चरिपोः बहिर्दिष्टेरन्तर्दधितहृदये सूक्ष्मवपुषा नदन्नुच्चैस्तत्राप्यखिल भुवनान्ते च मृगयन् बियायातं मत्वा सकलु जितकाशी निववृते ततोऽस्य प्रह्लादः समजनिसुतो गर्भवसतो मुनेर्वीणापाणे अधिगतभवत् भक्तिमहिमा स वै जात्या दैत्यशिशुरपि समेत्य त्वयि रतिं गतस्त्वद्भक्तानां वरद परमोदाहरणतां सुरारीणां हास्यं तव चरणदास्यं निजसुते स दृष्ट्वा दुष्टात्मा गुरुभिरसि शिक्षच्चिरममुं गुरुप्रोक्तं चासौ इदमिदमभद्राय दृढमिति अपाकुर्वन् सर्वं तव चरणभक्त्यैव ववृधे अधीतेषु श्रेष्ठं किमिति परिपृष्टे ततनये भवद्भक्तिं वर्याम् अभिगदति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सहजमतिरस्त्येत्यभिविदन् वधोपायानस्मिन् व्यतनुत भवत्पादशरणे स शूलैराविद्धः सुबहुमदितो दिग्गजगणैः महासर्पैर्दष्टोऽभ्यनशन गराहारविदुतः गिरीन्द्रावाक्षिप्तोऽप्यहः परमात्मन् अयि विभो त्वयि न्यस्तात्मत्वात् किमपि न निबीडाम् अभजत ततः शङ्काविष्टः स पुनरतिदुष्टो स जनको गुरुक्त्या तद्गेहे किल वरुणपाशैस्तम् अरुणत् गुरोश्चासान्निध्ये स पुनरनुगान् दैत्यतनयान् भवद्भक्तेस्तत्त्वं परममपि विज्ञानमशिषत् पिता शृण्वन् बालप्रकरमखिलं त्वत्तुतिपरं रुषान्धप्राहैनं कुलहतक कस्ते बलमिति बलं मे वैकुण्ठः तव च जगतां चापि स बलं स एव त्रैलोक्यं सकलमिति धीरोऽयमगदीत् अरे क्वासौ सकलजगदात्मा हरिरिति प्रभिन्ते स्म स्तम्भं चलितगरवाळो दितिसुतः अतः पश्चाद्विष्णो न हि वदितुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय मां कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय मां सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।